अथ श्री सूक्तम् ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो मावह तामावह जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषाणः अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनी श्रियम् देवीमुपवये श्रीर्मा देवी जुगताम् कांसोऽस्मिताम् हिरण्यप्राकाराम् मात्राम् ज्वलन्तीम् नृपाम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीम् शरणम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसो विजात वनस्पतिस्तो वृक्षोऽथ बिल्वः तस्य फलानि तपसानुगन्तो मा अन्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे श्रुत्तिकासामलाम् ज्येष्ठाम् अलक्ष्मीम् नाशयाम्यहम् अभूतिम सर्वृद्धिम् च सर्वाम् निर्णुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीचिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपह्वये श्रियाम् मनसामातोते वाचा सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीः प्रयतान्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनी आपः सृजन्तु स्निग्धानि चिकलीतस्मे गृहे निज देवी मातरम् श्रियम् वासय मे कुले आग्राम् पुष्करिणी पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो मावः आद्राम् जहकर्णीम् यष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो मावः तामावः जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् प्रभूतम् गावो दास्यो सुहान् भिन्देयम् पुरुषाणः यः शुचि प्रयतो भूत्वा जुह्या राज्यमन्वः सोक्तम् पञ्चदशर्चम् च श्रीकामः सततम् जपे महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीरवर्चस्वमायुष्य मारोग्यमाभिधाक्षोभमानम् महीयते धनम् धान्यम् पशुम् बहुपुत्रलाभम् दशत संवत्सरम् दीर्घमायुः अथ श्रीसूक्तम् ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो मावह तामावह जा
वेदो लक्ष्मी मन पगामिनी यस्याम हिरण्यम विन्देयम् गामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपवये श्रीर्मादेवी जुगतां कांसोऽस्मितां हिरण्याकारां मात्रां ज्वलन्तीं नृपां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वामृणे आदित्यवर्णे तपसोऽभिजात वनस्पतिस्तो वृक्षोऽथ बिल्वः तस्य फलानि तपसानुगन्तो मा अन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मि कीर्तिवृद्धिं ददातु मे चोत्तिकासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं सर्ववृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्पाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियां मनसा मातोते वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः प्रयतान्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलीतवस्मे गृहे निजदेवी मातरं श्रियं वासय मे कुले आग्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आद्राञ्जःकर्णीं यष्टिं सुवर्णां हेममालिनीं सौर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो सुहान् भिन्देयं पुरुषाणः यः शुचि प्रयतो भूत्वा जुह्या राज्यमन्वः सोक्तं पञ्चदशर्चं च श्रीकामः सततं जपे महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीरवर्चस्वमायुष्यमारोग्यमाभिधाक्षोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं दशत संवत्सरं दीर्घमायुः अथ श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावः जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणः अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं
श्रियं देवीमुपवये श्रीर्मादेवी जुगतां कांसोऽस्मितां हिरण्याकारां मात्रां ज्वलन्तीं नृपां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो विजात वनस्पतिस्त वृक्षोऽथ बिल्वः तस्य फलानि तपसानुगन्तो मा अन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मि कीर्तिवृद्धिं ददातु मे श्रुत्तिकासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं सर्ववृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्पाङ्करीचिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियां मनसा मातोते वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः प्रयतान्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलीतवस्मे गृहे निजदेवी मातरं श्रियं वासय मे कुले आग्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहा आद्राञ्जःकर्णीं यष्टिं सुवर्णां हेममालिनीं शौर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावहा तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो सुहान् भिन्देयं पुरुषाणां यः शुचि प्रयतो भूत्वा जुह्या राज्यमन्वहान् सोक्तं पञ्चदशर्चं च श्रीकामः सततं जपे महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीरवर्चस्वमायुष्यमारोग्यमाभिधाक्षोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं संवत्सरं दीर्घमायुः अथ श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणः अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपवये श्रीर्मादेवी जुगतां कांसोऽस्मितां हिरण्याकारां मात्रां ज्वलन्तीं नृपां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं।
वये श्रियं चंद्रां प्रभासां जससा ज्वलन्तीं श्रियं लोके देवजुष्टां उदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेन्नश्यतां त्वां वृणे आदित्यवर्णे तपसो विजातो वनस्पतिस्तो वृक्षोऽथ बिल्वः तस्य फलानि तपसानुगन्तो मा अन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मि कीर्तिवृद्धिं ददातु मे चोत्तिकासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम सर्ववृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीचिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियां मनसा काममातोते वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः प्रयतान्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलीतवसमे गृहे निजदेवी मातरं श्रियं वासय मे कुले आग्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावहा आद्राञ्जःकर्णीं यष्टिं सुवर्णां हेममालिनीं सौर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावहा तामावह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो सुहान् भिन्देयं पुरुषाणां यः शुचि प्रयतो भूत्वा जुह्या राज्यमन्वहान् सोक्तं पञ्चदशर्चं च श्रीकामः सततं जपे महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीरवर्चस्वमायुष्यमारोग्यमाभिधाक्षोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं संवत्सरं दीर्घमायुः अथ श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणी सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणः अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपवये श्रीर्मादेवी जुगतां कांसोऽस्मितां हिरण्यकाकारां मात्रां ज्वलन्तीं नृपां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां जससा ज्वलन्तीं श्रियं लोके देवजुष्टां उदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेन्नश्यतां त्वां वृणे
aditya varne tapaso vijato vanaspatispa vrakshota vilvaha tasya phalani tapasanugantu ma antarayasya bahya alakshmi upaitumam devasakaha kirtishya marinasaha radar bhotos virajdeshmi kirti mriddhim dadatume chottika samalam jeshtham alakshmim nasayamyaham abhotim sarvabhriddhim cha sarvam nirudme grihat gandhadvaram juradharsam nitta pushtam karichirim isharim sarvabhutanam tamiho pabhaye sriyam manasakama matote vacha satyam asimahi pasonam ropa mannasya mai sri prayatanyasah kardamena prajabhuta mai sambhava kardama sriyam vasayame kule mataram padmamalini apasrijantu sridhani chikalita vasme grihe nija devi mataram sriyam vasayame kule agram puskarni pushtim pingalam padmamalini chandram hiranmayim lakshmi jata vedo mahavaha adram jahkarnim yashtim sovarnam hema malinim soryam hiranmayim lakshmim jata vedo mahavaha tamavaha jata vedo lakshmim manapagaminim yasyam hiranyam prahutam gravo dasyo suhan dindeyam purushanaham yah suci prayato bhotva juhya rajya manvahan soktam panjada sarchancha srikama satatam jape mahalakshme cha vidamahe vishnu patne cha dhimahi tanno lakshmi prachodayat sri ravarchasva mayusya marogya mabitha chobhamanam mahiyate dhanam dhanam pasum bahu putra labham sate samvatsaram dirghamayuh atha sri suktam om hiranyavarnam harini suvarna rajatasrajam chandram hiranmayim lakshmim jata vedo mavaha tam avaha jata vedo lakshmi manapagaminim yasyam hiranyam vindeyam gamasvam purushanaham asvapurvam ratamadhyam hastinada pramodini sriyam devi mupavaye sirmadevi jukatam kansosmitam hiranyam prakaram madram jalantim trittam tarpayantim padme sthitam padma varnam tamiho pavaye sriyam chandram prabhasam jasasa jvalantim sriyam loke deva dushtam udaram tam padminim saranam prapadye alakshmirmin nasyatam tamvane aditya varane tapaso vijato vanaspatispa vrakshota vilvaha tasya phalani tapasanugantu ma antarayasya bahya alakshmi upaitumam devasakaha kirtishya marinasaha radar bhoto
Vasteshmin Kirti Mridvim Dadatume Chottika Samalam Jeshtham Arakshmim Nasayamyaham Abhotim Samaradhincha Sarvam Nirudme Grihat Gandhadvaram Juradharsam Nitya Pushtam Karishirim Isharim Sarvabhutanam Tamiho Pabhaya Sriyam Manasakama Matutim Vaja Satyam Asimahi Pasunam Ropa Mannasya Mai Sri Sriyatam Yasaha Kardamena Prajabhuta Mai Sambhava Kardama Sriyam Vasaya Mekure Mataram Padmamalini Apasrijantu Sridhani Chikalita Vasme Grehe Nija Devi Mataram Sriyam Vasaya Mekule Agram Puskarni Pushtim Pingalam Padmamalini Chandram Hiranmayim Lakshmi Jataredo Mahavaha Adram Jakarim Yashtim Sovaranam Hemamalini Suryam Hiranmayim Lakshmi Jataredo Mahavaha Tamavaha Jataredo Lakshmi Manapagamini Yasyam hiranyam prabhutam Gravo dasyo suhan Hindeyam purushanaham Yatsuchi prayato bhotva Juhya rajya manvahan Soktam panjada sarchancha Sri kama satatam jape Mahalakshmi cha vidamahe Vishnu patne cha dhimahi Tanna Lakshmi Prachodayat Sri Ravarchasya Mayusya Marogya Mabitha Chobhamanam Mahiyate Dhanam Dhanam Pasum Bahu Putra Labham Nasate Samvatsaram Dirgha Mayuhu Atha Sri Suktam Om Hiranyavarnam Harini Suvarna Rajatasrajam Chandram Hiranmayim Lakshmim Jatavedo Mahavaha Tamavaha Jatavedo Lakshmi Manapagaminim Yasyam Hiranyam Vindeyam Gamaswam Purushanaham Aswapurvam Ratamadhyam Hastinada Pramodini Sriyam Devi Mupavaye Sirma Devi Jukatam Kansosmitam Hiranyakakaram Madram Jantim Trittam Tarpayantim Padme Sthitam Padma Varnam Tamiho Pavvaye Sriyam Chandram Prabhasam Yasasa Jwalantim Sriyam Loke Deva Jushtam Udaram Tam Padminim Saranam Prapadye Alakshmirmin Nasyatam Tamre Aditya Varane Tapaso Vijato Vanaspatispa Vrakshota Vilvaha Tasya Phalani Tapasana Danto Ma Antaraya Chavaya Alakshmi Upaitumam Devasakaha Kirtishcha Marinasaha Radar Bhotos Virajeshmin Kirti Mridvim Dadatume Chottika Samalam Jeshtham Arakshmim Nasayamyaham Abhutim Samaradhincha Sarvam Nirudme Grihat Gandhadvaram Juradharsam
निर्दपुष्टां करीचिणीम् ईश्वरीं सर्वभूतानां तामिहोपव्यये श्रियां मनसः काममादोते वाचा सत्यमसीमहि पशूनां लोपमन्नस्य मयि श्रीः प्रयतान्यसः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपः सृजन्तु स्निग्धानि चिकलेतवस्मे गृहे निजदेवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहा आद्रां जहकर्णीं यष्टिं सुवर्णां हेममालिनीं शौर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावहा तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो सुहान् भिन्देयं पुरुषाणां यः शुचि प्रयतो भूत्वा जुह्या राज्यमन्वहान् सोक्तं पञ्चदशर्चं च श्रीकामः सततं जपे महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीरवर्चस्वमायुष्य मारोग्यमाभिधाक्षोभमानं महीयते धनं धान्यं पशुं भौ पुत्रलाभं संवत्सरं दीर्घमायुः।